कक्षा सप्तमी तृतीयः पाठः श्रद्धावान् लभते ज्ञानम्। चलन्तु सरलतया पठामः। श्रद्धावान् लभते ज्ञानम् अर्थात श्रद्धावान ही ज्ञान प्राप्त कर पाता है। श्रद्धावान लभते ज्ञानम्, श्रद्धावान ज्ञान को प्राप्त करता है। अस्माकं सर्वेषां जीवनस्य मुख्यम उद्देश्यम ज्ञान प्राप्ति ही अस्ति। हम सभी के जीवन का मुख्य उद्देश्य ज्ञान प्राप्ति ही अस्ति। मनुष्यः आजीवनं ज्ञानम् अर्जयति, तस्य अर्जित ज्ञानस्य एव आधारेण स्वजीवनं जीवति। मनुष्यः आजीवनं ज्ञानं या अर्जयति, आजीवनं ज्ञानम अर्जयति, तस्य अर्जित ज्ञानस्य उस कमाए हुए ज्ञान का आधारेण, उसी ज्ञान कमाए हुए ज्ञान के आधार से स्वजीवने जीवति, अपना जीवन जीता है। यस्य समीपे बहुज्ञानं भवति सः लोके विद्वान् मन्यते। यस्य समीपे बहुज्ञानं भवति सः लोके संसारे विद्वान् मन्यते, ज्ञानवान् मन्यते इति। अतः विद्वान् सर्वत्र पूज्यते। विद्वान् सर्वत्र पूज्यते। स्मरतु एतत् प्रसिद्धं सूक्तिः, विद्वान् सर्वत्र पूज्यते। एतत् कथनम् अपि प्रसिद्धम् अस्ति। ज्ञानस्य प्राप्तिः गुरोः आचार्यस्य वा सकाशात् भवति, परन्तु तस्य अभ्यासः पुस्तकेन स्वाध्यायेन च भवति। ज्ञानस्य प्राप्ति गुरुः आचार्यस्य वा सकाशात् तो भवति। सकाशात् इत्युक्ते सामने, आचार्यस्य सकाशात् या गुरुः सकाशात् भवति, परन्तु किन्तु तस्य अभ्यासः पुस्तकेन स्वाध्यायेन च भवति। तस्य अभ्यासः, कस्य अभ्यासः? अर्जित ज्ञानस्य अभ्यासः, ज्ञानस्य अभ्यासः। ज्ञानस्य अभ्यासः कथं भवति? पुस्तकेन स्वाध्यायेन च भवति। पुस्तकेन स्वाध्यायेन च भवति। प्राचीनकालात् एव अस्माकं देशे ज्ञानपरम्परा अतीव समृद्धा अस्ति। प्राचीनकालात्, पूर्वकालात् एव अस्माकं देशे ज्ञानपरम्परा, ज्ञानस्य परम्परा अतीव समृद्धशाली अस्ति। अतीव समृद्धशाली अस्ति, विशाल अस्ति। एतस्य अर्थः अग्रे गीतायां श्रीकृष्णः वदति। किं वदति गीतायां भगवान् श्रीकृष्णः? गीतायां भगवान् श्रीकृष्णः वदति, न हि ज्ञानेन सदृशं पवित्रमिह विद्यते। न ही अर्थात न ही ज्ञानेन सदृशम, ज्ञान के सदृश पवित्रम, पवित्र इह विद्यते, कोई दूसरा इस संसार में विद्यमान नहीं है। नहीं ज्ञानेन सदृशम पवित्रम इह विद्यते, ज्ञान के सदृश पवित्र और श्रेष्ठ इस संसार में नहीं है। अतः अस्मिन् लोके ज्ञानेन एव धनम, अतः इस लोक में ज्ञानम एव धनम भवति, वैभवं प्रतिष्ठा च प्राप्यते। ज्ञानस्य एव वैभवं प्रतिष्ठा च प्राप्यते, परन्तु ज्ञानं सः एव नरः प्राप्नोति यस्य मनसि श्रद्धा भवति। किन्तु ज्ञान कः प्राप्नोति? ज्ञानं सः नरः प्राप्नोति यस्य मनसि श्रद्धा भवति। ज्ञान वही प्राप्त कर सकता है जिसके मन में श्रद्धा, निष्ठा होती है। श्रद्धावान मनुष्यः सरलतया ज्ञानं प्राप्य जीवने आनंदं प्राप्नोति। जीवने आनंदं प्राप्नोति। श्रद्धावान मनुष्य सरलतया, सहजतया, सरलतया ज्ञानं प्राप्तुं शक्नोति और आनंदेन जीवनं यापयति। बालकः विद्यालयम् आगत्य कलहं करोति। यह बालकः विद्यालयम् आगत्य कलहं करोति। कलहम् इत्यस्य अर्थः भवति कोलाहलं या न पठति, इतस्ततः भ्रमति, न पठति। तो यह बालकः विद्यालयम् आगत्य कलहं करोति, सर्वत्र मालिन्यं प्रसारयति, यदा कदा
अध्यापकांच निंदति, जो बालक विद्यालय में आकर के कोलाहलम करोति, सर्वत्र मालिन्यम प्रसारयति, मलिनता प्रसारयति, गंदगी प्रसारयति, यदा कदा अध्यापकांच निंदति, कभी कभी अध्यापकों की भी निंदा कर देता है। सह बालकः कदापि ज्ञानम न प्राप्नोति, सह बालकः कदापि ज्ञानम न प्राप्नोति, वह बालक कभी भी ज्ञान प्राप्त नहीं कर सकता। अपरतः आदर्श बालकः प्रातः मातरं पितरंच नमति, आदर्श बालकः इत्यस्य अर्थः भवति उत्तमः बालकः। उत्तमः बालकः कः? प्रातः मातरं पितरं च नमति, यह बालकः प्रातः माता पिता को नमस्कार करता है, प्रणाम करता है। नित्यं विद्यालयं गच्छति, प्रतिदिनं विद्यालयम् अपि गच्छति, और आज्ञापालनं च करोति, आज्ञां च पालयति या आज्ञापालनं करोति। सः सर्वदा सत्यं वदति, और वह हमेशा सत्य बोलता हो, झूठ न बोलता हो। एतादृशा बालकः श्रद्धावान भवति, इस प्रकार का बालक श्रद्धावान होता है, या इस प्रकार के बालक को श्रद्धावान कहते हैं। आनंदपूर्वकं च जीवनम जीवति, और आनंदपूर्वक जीवन जीता है, जीवनम जीवति। श्रद्धावान लभते ज्ञानम तत्परः संयतेन्द्रियः, श्रद्धा विषय, श्रद्धा किं भवति तस्य विषये गीतायां श्रीकृष्णः वदति। किं वदति? गीतायां वदति, श्रद्धावान लभते ज्ञानम तत्परः संयतेन्द्रियः। अतः अर्थात श्रद्धावान, यह नरः श्रद्धावान भवति, सः एव ज्ञानं प्राप्तुं शक्नोति। श्रद्धावान भवति, तत्परः भवति, तत्परः उत्सुक, संयतेन्द्रियः अर्थात संयम, उसकी इंद्रियों का उस संयम हो, उसके वश में, उसका मन लगे पढ़ाई में, उसका स्वाध्याय में मन लगे, और श्रद्धावान हो और तत्पर हो, इस प्रकार का व्यक्ति ज्ञान प्राप्त कर सकता है। अतः भगवतः श्री कृष्ण आज्ञां पालयेमः, कृष्णस्य आज्ञां पालयेमः। अतः भगवान कृष्णस्य वयम आज्ञां पालयेमः, हमें भगवान श्री कृष्ण की बात माननी चाहिए। वयम सर्वदा पठने मग्नाः भवेम, हम सब सर्वदा पठने मग्नाः, मग्नाः इत्यस्य अर्थः भवति लीन, युक्त। पठने मग्नाः अर्थात पढ़ने में मग्न हो। अनुशासनं च कुर्यामः, और अनुशासन कुर्याम करें। अनेन वयम देशस्य श्रेष्ठाः नागरिकाः भवामः, इस प्रकार से हम सब देश के श्रेष्ठ नागरिक हो सकते हैं। पाठ पठनात् पूर्वं वयम एकवारं पुस्तकस्य शब्दार्थम अपि स्मरामः, तर्हि एतस्य पाठस्य अवबोधनं सम्यक्तया भविष्यति। नमस्कारः, धन्यवादः।